सर्वेभ्यो नमो नमः। भवतां समेषां स्वागतं बृहदारण्यकोपनिषदः परिचयः इत्यस्मिन् पाठे। पूर्वस्मिन् पाठे भवन्तः पञ्चमहायज्ञानां परिचयः इति पठितवन्तः। पञ्चमहायज्ञानां महत्त्वविषयेपि पठितवन्तः। पञ्चमहायज्ञानां यः विधिः अस्ति तद्विषयेपि भवन्तः पठितवन्तः। इदानीं भवन्तः बृहदारण्यकोपनिषदः इति विषये ज्ञास्यन्ति। अस्य पाठस्य अध्ययनेन बृहदारण्यकोपनिषदः इति उपनिषद्विषये ज्ञास्यन्ति। बृहदारण्यकोपनिषदि कति अध्यायाः इति ज्ञास्यन्ति। मोक्षविषये ज्ञास्यन्ति। ब्रह्म प्राप्य अमरत्वं कथं प्राप्तुं शक्यम् इत्यपि ज्ञास्यन्ति। तत्र शुक्लयजुर्वेदस्य द्वे शाखे स्तः, माध्यन्दिनी कारणशाखा च। उभयोः ब्राह्मणग्रन्थाः शतपथ नाम्ना प्रसिद्धाः सन्ति। बृहदारण्यकोपनिषद् इयं न केवलं तत्त्वज्ञानदृष्ट्या अतीव प्रामाणिका वर्तते, अपितु आकारदृष्ट्यापि अतीव विशालमस्ति। ब्रह्मज्ञान निरूपणस्य दृष्ट्यापि अतुलनीयः अस्ति। बृहदारण्यकोपनिषत् षडध्यायेषु विभक्तो विद्यते। एते अध्यायाः 47 खण्डत्वेन विभक्ताः। एते खण्डाः ब्राह्मणानि इत्याख्यायन्ते। एतानि च ब्राह्मणानि पुनः लघुपरिच्छेदात्मनः पृथक् कृतानि। एते च खण्डिका शब्देन आहूयन्ते। एषा च उपनिषत् पुनः अन्यरूपेण विभक्ता मधुकाण्डं, मुनिकाण्डं, खिलकाण्डमिति काण्डत्रयात्मना। प्रत्येकस्मिन् काण्डे अध्यायद्वयम् अन्तर्भवति। अत्र प्रथमोऽध्यायस्य परिचयः प्रस्तूयते। प्रथमाध्याये षड्ब्राह्मणानि सन्ति। प्रथमस्य अश्वब्राह्मणमिति नामधेयं। यज्ञीय अश्वस्य शरीरम् अश्वमेधयज्ञस्य देवतायाः प्रजापतये विराडरूपत्वेन अत्र वर्णितम्। प्रजापतिरूपा काललोकदेवताश्च यज्ञीयाश्वे अध्यारोपिताश्चेत् अश्व एव प्रजापतिर्भवति। प्रथमाध्यायस्य द्वितीयखण्डे अश्वमेधे उपयुज्यमानस्य अग्नेः उत्पत्तिः जगद्विकासस्य वर्णिता। पिण्डावस्थायां स्थितया मृदा यथा कुम्भादयः आवृत्ताः तथा नामरूपात्मकमिदं जगत् सृष्टेः पूर्वं मृत्युना आवृतम् आसीत्। मृत्युरेव प्रजापतिः। प्रथमखण्डे अश्वयु अत्र अग्निः प्रजापतित्वेन उपास्य इति वर्णितम्। तृतीयखण्डस्य उद्गीथब्राह्मणमिति नाम देवासुरयोः मध्ये प्रवृत्ता स्पर्धा अत्र वर्ण्यते। प्रजापतिः भावं प्राप्तुं साधनभूतानि कर्माणि यत्र उच्यन्ते। बहुसंख्यायुक्तान् असुरान् जेतुं सुराः ज्योतिष्ठोम यज्ञे प्रवृत्ताः। वाग्घ्राणचक्षुः श्रोत्र मन इन्द्रियाणि उद्गीथं गातुं प्रार्थयामाशु। तैश्च अङ्गीकृतं। तदा असुराः उद्गात्रिभिः देवा अस्मान् अतिशैरते इति ज्ञात्वा तानि सङ्गरूपेण पापेन अघ्नन्। यदा ते उद्गीथं गायन्तं प्राणमघ्नन् तदा लोष्टायु विनेशु। प्राणः शरीरेन्द्रियाणां रसः। शरीरेन्द्रियोपासनां विहाय प्राण एव उपास्य इत्यनेन ज्ञायते। इन्द्रियाणां पापं निर्वाय पुनः देवत्वमपि प्राणेनैव स्थापितं। वेदरूपः प्राण एव विराडरूपेण प्रजापतिः। प्राणोपासना उपासकं प्रजापतिलोकं गमयति। चतुर्थखण्डस्य पुरुषविधनिरूपणम् इति नामधेयं ब्राह्मणं। सृष्टेः पूर्वं प्रजापतिरेव आसीत्। स एक एव आसीत्। अतः भीतः सः द्वितीयमैक्षत। सः सत्यसङ्कल्प इत्यत्र सम्परित्यक्त्व स्त्रीपुरुषप्रमाणः अभवत्। स यथा पुरुषं स्थितिः आत्मनः भिन्नं द्वितीयं शरीरं सृष्ट्वा तद्वेधा अकरोत्। तेन दम्पती जातौ। पुरुष अधर्मस्य मनुरिति ललनार्धस्य
शतरूपेति नामनि बभूवतुः। एतौ भिन्नप्राणिनां स्त्रीपुरुषौ भूत्वा समानप्राणिनः असृजताम्। आत्मनः सृष्टं जगत् आत्मना अभिन्नमिति ज्ञातवान् प्रजापतिः। अनन्तरम् अग्न्यादीन् देवान् ससर्ज। आत्मतत्त्वं सर्वस्मादपि श्रेष्ठमिति पुत्रमित्रादिभ्योऽपि प्रियतमम् आत्मा इत्येव उपासीत् इत्यत्र सम्यक् वर्णितम्। आत्मैव प्रियमिति यः जानाति तस्य प्रियं वस्तु न नश्यति। पूर्वम् अव्याकृतरूपेण स्थितं जगत् नामरूपाभ्यां व्याकृतम्। आत्मा कोशे छुरिव काष्ठे वह्निरिव समस्तशरीरे नख शिखान्त व्याप्तः अस्ति। स च सामान्यरूपेण विशेषरूपेण च तत्र भवति। सः प्राणने प्राणिति वचने वागिति दर्शने चक्षुरिति श्रवणे श्रोत्रमिति मनने मनिति आख्यायते। एतानि नामानि कर्मविशेषात् आगतानि। ततः देवासु अग्निब्रह्मणः इन्द्र वरुण सोम यम ईशानादयः क्षत्रियाः वसुरुद्रादित्यादयः वैश्याः पूषा शूद्राः। एतेन मनुष्येषु अपि चत्वारः भेदाः अभवन्। अज्ञानी यत्र कुत्रापि जातोऽपि आदेव पिपीलिकं भोग्यः भवति। सर्वेपि पंचयज्ञैः देवताभ्यः ऋषिभ्यः पितृभ्यः मनुष्येभ्यः भूतेभ्यश्च ऋणं प्रत्यर्पयेयुः इति अत्र वर्णितम्। कामप्रेरितः मानवः आत्मना सृष्टेः जाले पतितः कीट इव स्वकर्मसूत्रग्रथितः क्लिश्यति। आत्मोपासना तस्य तरणोपायः। पंचमखण्डस्य सप्तान्नब्राह्मणमिति नाम अस्ति। अत्र अन्नं सप्तधा विभज्य वर्णितम्। एकमन्नं सर्वेषां सामान्यं। यः शरीरधारणार्थमेवान्नं खादति सः पापात् मुक्तः न भवति। देवताभ्यः दत्तं पयः अपरमन्नं। वाङ्मनः प्राणात्मकानि अवशिष्टानि त्रीणि अन्नानि। यः अनन्ततया उपासते सः अनन्तलोकान् जयति। संवत्सररूपी प्रजापतिरेव कालः। एतेन सृष्टानि इन्द्रियाणि वागादीनि परस्पर स्पर्धन्ता किन्तु श्रमरूपेण मृत्युना गृहीतानि। किन्तु प्राणं गृहीतुं न शक्नोत् मृत्युः। ततः श्रान्तानि इन्द्रियाणि प्राणरूपं प्राप्य मर्त्यशरीरे अमृता अन्यभवन्। एवं अग्न्यादित्यचन्द्रादयः देवताः वयं सूर्यदेवता व्यापारमत्यजन्तः भवाम इति निर्णयिषुः। आत्मरूपप्राणः प्राण अधिदैवतरूपी वायुश्च स्वकीयकार्यकर्तुम् अशक्ताम्। अतः पुरुषः चिन्तयेत् सर्वप्राणिषु विद्यमानाः वागादयः अग्न्यादयश्च मत्स्वरूपा एव। अहमेव प्राणोपासनां कुर्यामिति। एतस्याः फलं प्राणासायुज्यं साध्य साधन लक्षणं व्याकृत अव्याकृत जगत् सर्वं नाम रूप कर्मात्मकं। नाम रूप कर्माणि परस्परम् आश्रयभूतानि परस्परम् अभिव्यक्तेः कारणभूतानि एकस्मिन् अन्यानि प्रलयं गच्छन्ति। परस्परम् आश्रितानि त्रीणि काष्ठानि भवन्ति। एतानि परमात्मनः उपाधिभूतानि। अथ द्वितीयाध्यायस्य परिचयः प्रस्तूयते। द्वितीयाध्याये पूर्वम् अविद्याविषयं संसारत्वं प्रतिपाद्य विद्याविषयम् आत्मतत्त्वं निरूपयितुं प्रवृत्तोऽयमध्यायः। अत्र षड्ब्राह्मणानि सन्ति। गार्ग्य अजातशत्रोः संवादरूपेण उपस्थितं प्रथमं ब्राह्मणम् एकया आख्यायिकया आरभ्यते। गर्गगोत्रीयः दृप्तबलाकिः काशीराज अजातशत्रवे ब्रह्मविद्याम् उपदेष्टुम् ऐक्षत। स च अविद्याविषयकं सोपाधिकब्रह्मैव जानाति स्म। तथा हि आदित्ये चन्द्रे विद्युति आकाशे
वायौ अग्नौ जले गच्छन्तं पश्चाज्जायमाने शब्दे दिक्षु तमसि हिरण्यगर्भे च विद्यमानं पुरुषं ब्रह्मेति व्यजानात्। किन्तु अजातशत्रुः निरुपाधिक आत्मतत्त्वमेव अधिगतवान् आसीत्, अतः तदेवोपदिदेश। तृतीये ब्राह्मणे ब्राह्मणः रूपद्वयं वर्णितम्। एकं मूर्तं मर्त्यं परिच्छिन्न साधारणधर्मयुक्तमस्ति, अपरम् अमूर्तं मृतपरिच्छिन्नं परोक्षशब्दवाच्यं च। एतद् रूपद्वयं विद्यमानः अरूपे ब्राह्मणि अध्यारोपितम्, अतः तन्निरूपितं भवति पृथिवी जलाग्निभ्यः मूर्तमेतत्, वायवाकाशाभ्यः अमूर्त च। नेति नेति पदे मूर्तत्वामूर्तत्वादि समस्त विशेषान् निषेधयन् ब्रह्मस्वरूपं निरूपयत्। पंचम ब्राह्मणे प्रथम द्वितीयाध्यायोः अर्थ संगृह्योक्तः जगत् सर्वमपि परस्परम् उपकार्य उपकारकं च भवति, अतः आत्मनः एव संजाय आत्मानमेव प्राप्य आत्मन्येव लीयते। परमात्मा सर्वेषां प्राणिनाम् अधिपतिः। परमात्मनि सर्वे प्राणिनः, सर्वाः देवताः, सर्वे लोकाः, सर्वे जीवात्मनश्च समर्पिताः। तद्यङ्गार्थर्वणः हयशीर्षा अश्विभ्याम् आत्मविद्याम् उपदिदेश इति वर्णितम्। अथ च तृतीयोऽध्यायस्य परिचयः प्रस्तूयते। नवब्राह्मणानि सन्ति तृतीयाध्याये। आद्य अध्यायद्वयस्य मधुकाण्डमिति नामधेयं। तृतीयचतुर्थयोः मुनिकाण्डमित्याख्या वर्तते। तत्र प्रथमे आश्वलब्राह्मणे ज्ञानिभिः सह संवादज्ञानप्राप्तेः साधनमिति सूचिते वर्तते। जनको वैदेहः बहुदक्षिणं यागम् आचरत्। तत्र कुरुपञ्चालेभ्यः ब्राह्मणाः समायाताः। तेषु कः ब्रह्मनिष्ठः इति जनकस्य जिज्ञासा अभवत्। सः सहस्रं गाः अलङ्कृत्य पुरतः संस्थाप्य जगात्। इस्मासु ब्रह्मनिष्ठः एताः नेतुम् अर्हति इति। तदा याज्ञवल्क्यः स्वशिष्यं ताः गाः गृहं नेतुम् अज्ञापयामास। एतद् दृष्ट्वा सर्वे क्रुद्धाः याज्ञवल्क्यं बहुधा अप्राक्षुः। अश्वलः पुरतः समागत्य अष्टौ प्रश्नान् पप्रच्छ। याज्ञवल्क्यः सर्वेषां प्रश्नानाम् उत्तरं दत्तवान्। तस्य महिमानमवगत्य अश्वः तूष्णीं बभूव। द्वितीये ब्राह्मणे आर्तभागो जारत्कारवः याज्ञवल्क्यं षट् प्रश्नान् पप्रच्छ। तेषु षष्ठः प्रश्नः प्रमुखोऽस्ति। अज्ञानिनः पुरुषस्य मरणानन्तरं कीदृशी गतिः इति। तदा याज्ञवल्क्यः जनसम्मर्दे निर्णयो अनुचित इति एकान्तं गत्वा चर्चा विधास्याम् इत्यवदत्। तदनु तौ एकान्तं गत्वा सम्यक् विचार्य निर्णयं चक्रतुः। अतो मनुष्यः पुण्यकर्मणा पुण्यो भवति, पापकर्मणा पापो भवति। तदा आर्तभागः तूष्णीं बभूव। तृतीयं भुज्य ब्राह्मणं कर्मफलम् उत्तमं च चेदपि संसारे अंतर्गतं सोपासनं कर्म मोक्षप्रदं न इत्यत्र प्रतिपादितम्। चतुर्थ ब्राह्मणे विषयेन्द्रियग्रस्तः आत्मा अस्ति उत नास्ति चेत् कः स्वरूपः। यदि आत्मा अस्ति तस्य स्वरूपः कः। एवं आत्मानं विविक्तया ज्ञातुमेतत् ब्राह्मणम् आरब्धं। साक्षात् अपरोक्षतया विद्यमानं ब्रह्म सम्यक् बोधयतु इति उषस्त चक्रायणः पप्रच्छ। याज्ञवल्क्यः उत्तरत् तत् प्राणापानव्यानद्वारा शरीरे क्रियां करोति। तदेव दृष्टि ज्ञात्री च अस्ति। अतः विषयवस्तुषु साक्षात् द्रष्टुं श्रोतुं मन्तुं ज्ञातुं वा अशक्यं। पंचमं कहोलब्राह्मणं। संसारबन्धात् मोक्षं प्राप्तुं सर्वसन्न्यास
सेन आत्मज्ञानमत्र निरूपितम्। आत्मा शोकमोहौ जरामरणे अतीत्य वर्तते। एतादृश आत्मानं विज्ञाय ब्राह्मणाः पुत्रवित्तलोकैषणां त्यक्त्वा भिक्षां चरन्ति। ब्रह्मज्ञानी कथमाचरति चेदति ब्रह्मज्ञानी एव। एषः याज्ञवल्क्यस्य सिद्धान्तः। षष्ठं गार्ग्यब्राह्मणं। पंचभूतानां विविधलोकानां च सूक्ष्मं सूक्ष्मतरं च तारतम्यं गार्ग्यः अपृच्छत्। अन्ते ब्रह्मलोकः केन व्याप्तः इति प्रश्ने कृते याज्ञवल्क्यः प्रश्नातीतस्य विषये प्रश्नः न करणीयः इत्युवाच। ब्रह्मस्वरूपम् अनुमानेन प्रमाणेन ज्ञातुं न शक्यते, शास्त्राचार्यद्वारैव अवगन्तव्यम्। सप्तमम् अन्तर्यामी ब्राह्मणम्। येन सूत्रेण इह परलोकाः संदृग्धाः तत् सूत्रं किम्? यः सर्वत्र अन्तर्यामी भूत्वा सर्वं नियन्त्रयति स कः? इत्य आरुणि उद्दालको अपृच्छत्। याज्ञवल्क्यः समदधात्। यः पृथिवी, अप, अग्नि, अंतरिक्ष, वायु, द्विलोक, आदित्यादि, चंद्र, नक्षत्र, आकाश, तमस, तेजः, सर्वप्राणी, वागादि, इंद्रिय, मनो, बुद्धेः एतस्सु अंतर्यामी भूत्वा नियमयति स एव अंतर्यामी। अंतर्यामी सकल भौतिक वस्तु अंतर्गतोपि तेषाम् आत्मा चेदपि तच्छरीरभूतानि तानि तं ज्ञातुं न पारयन्ति। सः साक्षिरूपः किन्तु न दृश्यते। अयं श्रोता किन्तु केनापि न श्रूयते। एषः मन्ता किन्तु मनोविषयः न। असौ ज्ञाता किन्तु केनापि न ज्ञायते। एषः एव सर्वेषाम् आत्मा स नित्यः। एतद्भिन्नं सर्वमपि अनश्वरम् इति। अष्टमम् अक्षरब्राह्मणम्। अस्नायादि विनिर्मुक्तं निरुपाधिकं साक्षात् अपरोक्षं सर्वान्तरं ब्रह्मोपदिशति। गार्गी पुनः प्रश्नद्वयम् अपृच्छत्। यत् द्युलोकस्योपरि पृथिव्या अधोऽस्ति यद्द्युलोकपृथिवीभूतं तदभ्यन्तरे च विद्यमानं यच्च भूत भविष्य वर्तमानमिति वर्ण्यते तत्सूत्रं किम्? तच्च केन व्याप्तमिति। प्रथमः प्रश्नः व्यक्तं जगत्सूत्रमित्युच्यते। तद् अव्यक्तेन आकाशेन व्याप्तम् इति याज्ञवल्क्यो वदत्। अव्यक्त आकाश केन व्याप्तः? गार्ग्याः पृष्टः याज्ञवल्क्यः तदक्षरमिति ब्राह्मणा वदन्ति। तदस्थूलम् अनर्णुह्रस्वदीर्घञ्च अनिन्द्रियमप्राणं च तन्न किञ्चित् अस्नाति। नवमं शाकल्यब्राह्मणम्। विदग्धः शाकल्यः कति देवता इत्यप्राक्षीत्। तदा याज्ञवल्क्यः देवता अगण्याश्चेदति ताः सर्वापि हिरण्यगर्भस्य विभूतयः। हिरण्यगर्भश्चैको अनन्तः। एषः अनन्तसंख्याकत्वेन विस्तृतो भवति, पुनरेको भवति। एकैकस्य हिरण्यगर्भस्य नामरूपादिभेदे कारण उपासना भेद एव। अथ चतुर्थोऽध्यायस्य परिचयः प्रस्तूयते। चतुर्थोऽध्यायः षड्ब्राह्मणत्वे विभक्तः। प्रथमब्राह्मणे जनकं वैदेहं समाध्वस्थितं याज्ञवल्क्यो अपृच्छत्। तदुत्तररूपेण जनकः स्वेन पूर्वं षडाचार्येभ्यो ज्ञातस्य ब्राह्मणः कानिचन लक्षणानि अवदत्। क्रमेण वाग् अधिष्ठातारम् अग्निं, प्राणाधिष्ठातारं वायुं, चक्षुरधिष्ठातारम् आदित्यं, श्रोत्राधिष्ठात्रीं दिशं, मनो अधिष्ठातारम् अग्निं, बुद्ध्यधिष्ठातारं प्रजापतिं, हिरण्यगर्भं च ब्रह्मेति अवर्णयत्। ब्रह्मैकपादित्य अवर्णयत् याज्ञवल्क्यः। द्वितीये याज्ञवल्क्यः ब्राह्मणः अवस्थात्रयम् उपादिशत्। जागृत, स्वप्न, सुषुप्ति अवस्थासु स्थूल सूक्ष्म कारण शरीरैः सह तादात्म्यं भजतः
आत्मनः विश्वः तेजसः प्राज्ञः इति नामत्रयमस्ति। सर्वात्मनि प्राज्ञे सर्वं लीयते चेत् न कोऽपि विशेषः अवशिष्यते। एषो अग्रह्यो अक्षयो असङ्गतो अस्ति। तृतीयं ब्राह्मणं ज्योतिर्ब्राह्मणम् इत्युच्यते। सुरेश्वराचार्यः एतद् अधिकृत्यैव स्वीयवार्तिके 570 श्लोकान् रचयामासुः। पूर्वतनब्राह्मणे परीक्षितस्य अवस्थात्रयस्य विवरणमस्ति। शरीरेन्द्रिययुक्तस्य प्राकृतमनुष्यस्य किं ज्योतिः इति जनकः पुनः पुनः अप्राक्षीत्। तदा याज्ञवल्क्यः आत्म चन्द्राग्नि वागात्मनां ज्योतींषि क्रमेण अवर्णयत्। चतुर्थे शारीरकब्राह्मणे जीवः कथं कदा अङ्गेभ्यो मुक्तो भवति इति विस्तारेण अवर्णि। मरणकाले जीवः मोहे इव इन्द्रियाणि उपसंहृत्य हृदयं प्रविशति। तदा इन्द्रिया अधिष्ठातृदेवतांशाः स्वस्वकारणं प्रति निवर्तन्ते। भविष्यज्जन्मनः वासनाः ज्ञात्वा शरीरस्य यस्मात् कस्मादपि अंगान् निष्क्रामति। उपासनाकर्म प्राक्तन कर्म फलानुभव वासना च एतम् अनुसरन्ति। स्वर्णकारः यथा हेम्ना आभरणानि रचयति तथा जीवः स्वकर्मानुगुणं नूतन शरीरं धारयति। पंचम ब्राह्मणे मधुमुनिकाण्डयोः आगमयुक्ति प्रतिपादितम् ब्रह्मत्वमुपसंहृतं। द्वितीयाध्यायस्य द्वितीयब्राह्मणं मैत्रेयी ब्राह्मणमेव पुनरत्रावृत्तं। षष्ठं वंशब्राह्मणं याज्ञवल्कीय काण्डाचार्याणां वंशं निरूपयति। अथ पंचमोऽध्यायस्य परिचयः प्रस्तूयते। अन्तिमं खिलकाण्डं पंचम षष्ठ अध्यायात्मकं निरुपाधिकब्रह्मणः स्वरूपमाद्येषु चतुर्षु अध्यायेषु निरूपितम्। अधुना सोपाधिकस्य शब्दार्थादिव्यवहारस्य विषयस्य ब्रह्मणः काश्चनोपासनाः बोधयितुं पंचम अध्यायः प्रवृत्तः। एष उपासनाक्रमः कर्माविरुद्धः अभ्युदय हेतुः कर्म मुक्ति साधकश्च। प्रथम ब्राह्मणं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय इत्यादि मंत्रेण आरभ्यते। अस्यार्थः पूर्णं जगत् पूर्णात् ब्रह्मणः आगतं ब्रह्मैव जगदिति अनुसंधाने कृते ब्रह्मैव अवशिष्यते। जगद्ब्रह्मणः एव आगतं चेदपि ब्राह्मणि कोऽपि परिणामः न भवति। अत्र ओंकारस्योपासना विहिता। ओमिति ब्रह्मणानां तत् ब्रह्म प्राप्त्या श्रेष्ठतम अद्वितीयं साधनमस्ति। ओम इत्येतत् ब्राह्मणः प्रतीकमस्ति। कठोपनिषद्यपि ओंकारस्य आलम्बनमेव श्रेष्ठमिति वर्णितं। मुण्डकेऽपि ओमित्येवं ध्यायत् इति वर्णितं। द्वितीयब्राह्मणे दम दान दयानाम् उपासनांगत्वं वर्णितं। हृदयस्थां बुद्धिं तृतीयब्राह्मणं स्तौति। बुद्धिः नामरूपकर्मणां प्रतिष्ठेति। सर्वप्राणिनाम् आत्मेति वर्णितं। हृदयब्रह्म सत्यम् इत्युपासनां विधातुं चतुर्थब्राह्मणम् आरब्धं। पंचम ब्राह्मणं सत्यब्राह्मणः स्तवं करोति। तच्छरीरभागेषु उपासनां विदधाति। आदित्यमण्डलस्थः पुरुषः अक्षिपुरुषः जीवात्मा च सत्यब्राह्मणः आकार विशेष एव। जीवात्मा उत्क्रमण समये आदित्यपुरुषानुग्रह भावे आदित्यमण्डलं रश्मिहीनमिव पश्यति। ब्राह्मणः अनेके उपाधयः सन्ति। तथा मनुष्योपाधिना विशिष्टस्य ब्राह्मणः उपासना विधानार्थं षष्ठं ब्राह्मणं प्रवर्तते। विद्युत् वाग्धेनुः जठराग्निः इत्यादिकं सर्वमपि ब्रह्मैव इत्युपासनां विधातुं
सप्तमाष्टम नवम ब्राह्मणानि आगतानि। प्राक् उपवर्णितोपासना ज्ञानवान् पुरुषः केन मार्गेण व्रजति तेन प्राप्यमाणं फलं किमिति दशमब्राह्मणे उक्तम्। एषः ब्रह्मलोके प्रजापतिरिव बहुकालं जीवति। जुरादिकम् अथवा शरीरस्य दाहार्थं नयनम् इत्यादिकं मनुष्येण तप इति मन्तव्यमिति एकादश ब्राह्मणं वदति। अन्न प्राणान् ब्रह्म इत्युपासीत् इति द्वादशे ब्राह्मणे विहितम्। प्राणम् उक्त यजुः साम छत्रात्मनः उपासीत् इति विधानार्थं त्रयोदश ब्राह्मणम् आरब्धम्। गायत्री इत्युपाधिना विशिष्टं ब्रह्मोपासीत् इति विधातुं चतुर्दशं ब्राह्मणम् आरब्धम्। गायत्र्याः पादचतुष्टयमस्ति। अथ षष्ठाध्यायस्य परिचयः प्रस्तूयते। तत्र षष्ठाध्याये पञ्चब्राह्मणानि सन्ति। प्राण एव ज्येष्ठः श्रेष्ठः इति प्रथमब्राह्मणे प्रतिपादितम्। एकदा वागाद्यधिकरणानि स्वस्वप्राधान्यं स्थापयितुं कलहायमानानि ब्राह्मणो अन्तिकं गत्वा अस्मासु कस्य श्रेष्ठत्वम् इत्यूचुः। पञ्चाग्निविद्या संसारगतिवर्णनं द्वितीयब्राह्मणे कृतम्। उत्तरमार्गेण गन्तुं साधनभूतां पञ्चाग्निविद्याम् उपदेष्टुम् आख्यायिका अस्ति। तृतीयं ब्राह्मणं श्रीमन्थकर्मोपदिशति। प्रागुपदिष्टां प्राणोपासनां जानत् एव अत्राधिकारः। महत्त्वं सम्पाद्य तेन यज्ञादिकर्म आवश्यकं। धनम् अर्जयितुं श्रीमन्थकर्म करणीयम्। अनन्तरम् एतद्विद्योपदेशकर्तॄणाम् आचार्याणां परंपरा उल्लिखिता अस्ति। सर्वेपि आचार्याः श्रीमन्थविद्यां स्तुवन्तः। एतया स्थाणुरपि पल्लवितः सशाखः भवति इत्यवर्णयन् एषा विद्या केवलं पुत्राय शिष्याय वा उपदेष्टव्या। चतुर्थब्राह्मणे पुत्र मंत्र मंथ कर्मोपदिष्टम्। योग्यः पुत्रः स्वस्मै स्वपित्रे च उत्तम लोकान् जयति। तादृशपुत्रं प्राप्तुम् एतत् कर्म साधकमस्ति। प्राणोपासको भूत्वा श्रीमन्थकर्म कृतवते एव पुत्रमन्थेऽधिकारः। अत्र शिशुजननात् पूर्वं परं च विहितानि कानिचन कर्माणि उक्तानि। पंचमे ब्राह्मणे सर्वस्यापनिषदः आचार्याणां परंपरा आहिरण्यगर्भ पौतिमासी पुत्रं विवृताः। बृहदारण्यकोपनिषत् षट्सु अध्यायेषु विभक्तोऽस्ति इति भवन्तः अधीतवन्तः। प्रथमाध्यायद्वये बहुदेवतोपासनात् अतिरिच्य स्थित आत्मतत्त्वं प्रतिपादितं। तृतीयचतुर्थयोः अस्याः उपनिषदः सारः निविष्टः। याज्ञवल्क्यः अत्र आत्मब्रह्मतत्त्वम् अत्यन्तं विस्तृतया प्रत्यपादयत्। विश्वविश्रुतमहर्षि याज्ञवल्क्यस्य आध्यात्मिकशिक्षायाः उपदेशः बृहदारण्यकोपनिषदः निम्नलिखितवाक्ये द्रष्टुं शक्यते। आत्मा वारे द्रष्टव्यः, श्रोतव्यो, मन्तव्यो, निनिदिध्यासितव्यो मैत्रेयी। अन्तिमाध्यायद्वये सर्वोपनिषत् प्रतिपाद्यस्य ब्राह्मणः पूर्णमदः इत्यादिना निर्देशः। सर्वोपास्तिः शेषत्वेन दमादिसाधनत्रय विधानं हृदयं ब्रह्म, सत्यं ब्रह्म, मनो ब्रह्म इत्यादि उपासनम्। षष्ठे अध्याये ज्येष्ठ श्रेष्ठ गुणत्वेन प्राणोपासनं। वागादि प्राणैः प्रजापति समीपं गत्वा कोऽस्माकं मध्ये वरिष्ठः इति प्रश्नस्य प्रजापतेः उत्तरम्। प्राणस्यान्न वस्त्र प्रतिपादनं पंचाग्निविद्याविधानं च। पुनर्जन्म सर्वप्रथम उल्लेखोऽपि अस्यां उपनिषदि प्राप्यते। अस्य पाठस्य अध्ययनेन बृहदारण्यकोपनिषदः ज्ञातवन्तः। बृहदारण्यकोपनिषदि कति अध्यायाः इत्यपि ज्ञातवन्तः। मोक्षविषये इत्यपि ज्ञातवन्तः। ब्रह्म प्राप्य अमरत्वं कथं प्राप्तुं शक्यम् इति ज्ञातवन्तः। प्राणः श्रेष्ठम्, आत्मा श्रेष्ठं, ब्रह्म श्रेष्ठम् इत्यपि ज्ञातवन्तः। भवन्तः अग्रिमे पाठे याज्ञवल्क्य मैत्रेयी संवाद विषयं सम्यक्तया ज्ञास्यन्ति